सः मुम्बै मध्ये एव निवासं करोति संस्कृतस्य सम्यक् अभ्यासं करोति तथा अन्यान् अपि पाठयति तस्य पठनम् अपि सम्यक् रीत्या भवति संस्कृतेन सह बहु भिन्नं भिन्नं विषयाः पठति जानाति तथा बोधयति अपि सर्वान् तर्हि श्री डाक्टर् प्रसाद महोदयम् अहं निवेदयामि कृपया एतस्मिन् दिनस्य मुख्यवक्तारूपेण अस्मान् बोधयतु डाक्टर् प्रसाद नमो नमः सर्वेभ्यो नमो नमः सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमादरम्। धन्यवादः किरण् महोदय, धन्यवादः सर्वेषां कृते। अद्य किरण् महोदय उक्तवान् अत्र आगत्य किञ्चित् अतिथिरूपेण भाषणं करोतु इति। अहं तु अल्पज्ञः एव, वर्षद्वयपूर्वमेव अहं संस्कृतपठनम् आरम्भं कृतवान्। इदानीं किञ्चित् किञ्चित् संस्कृतं वक्तुं शक्नोमि। भाषाविषये अपि मम ज्ञानं न्यूनमेव, भगवद्गीताविषये अपि मम ज्ञानं न्यूनमेव। परन्तु अतः अहं प्रथममपि वदामि, क्षन्तव्यः यदा कदा अहं दोषान् वदति चेत् अहं पूर्वमेव क्षमापणं वदामि। सामान्यतया भगवद्गीतायाः विषये वयं सर्वे जानीमः एव, सर्वे अत्र बालकेन्द्रछात्राः एव, ते सर्वे जानन्ति एव भगवद्गीता विषयस्य उपरि इति अहं चिन्तयामि। अतः गीतायाः विषये अधिकं न वक्तव्यम् इति अहं चिन्तयामि। गीतायां कति श्लोकाः सन्ति? बालकेन्द्रस्य कोऽपि छात्रा अण्म्यूट् कृत्वा वदतु, गीतायां कति श्लोकाः सन्ति? नव्या वदतु, नव्या, इदानीमेव नव्या अष्टादश अध्यायं पारायणं कृतवान्। सप्तशतं श्लोकाः सन्ति गीतायां। गीतायां कति अध्यायाः सन्ति? कोऽपि वक्तुम्? अष्टादश अध्यायाः सन्ति। कस्मिन् ग्रन्थे अस्ति भगवद्गीता? महाभारते अस्ति। महाभारतग्रन्थस्य एकः भागः एव भगवद्गीता। महाभारते अध्यायाः इति न वदति, पर्वः इति वदति। भिन्नभिन्नपर्वाणि सन्ति, द्रोणपर्वः, भीष्मपर्वः, तादृशं पर्वाणि सन्ति। कस्मिन् पर्वणि अस्ति भगवद्गीता? कोऽपि वक्तुं शक्यते कस्मिन् पर्वणि अस्ति? भीष्मपर्वणि। कः कं प्रति वदति भगवद्गीता? कृष्णः अर्जुनं प्रति वदति। अस्तु, कृष्णः अर्जुनं प्रति वदति। कस्मिन् सन्दर्भे वदति भगवद्गीता? अर्जुनः युद्धभूम्यां किञ्चित् निराशायुक्तः जातः, तस्मात् अर्जुनस्य समीपं कृष्णः वदति, तस्य उपदेशं करोति। जनाः इति पृच्छन्ति, ये जनाः, केचन जनाः इति पृच्छन्ति, युद्धसमये पाठयितुं शक्यते किम् इति। सप्तशतं श्लोकाः युद्धसमये पाठयितुं शक्यते इति जनाः पृच्छन्ति। पाठनं भिन्नभिन्नरीत्या अस्ति, पाठनं भिन्नभिन्नरीत्या अस्ति। वयं
गीतां पठामः चेत् बहु वर्षद्वय वर्षत्रय कार्यक्रम एव प्रथमं पदच्छेदं करणीयम् अनन्तरं पद संस्कारः करणीयः अनन्तरं पद अर्थम् अनन्तरम् अन्वयम् अनन्तरं भावार्थं तादृशं वयं तु संस्कृत बालिका बालिकाः एव बालक बालिकाः एव अतः बहु दीर्घ प्रोसेस् एव अस्माकं कृते भगवद्गीता पठनं परन्तु केचन जनाः केवलं शृणोति चेतेव शृण्वन्ति चेतेव पर्याप्तं तेषां मनसि अवगमनं भवति एव एकदर्शनेनैव बहवः कार्याणि वयं जानीमः एव इत्युक्ते अहम् आगच्छामि अहं गच्छामि भवान् आगच्छतु भवान् गच्छतु एतत् सर्वं केवलं एक्षन् कृत्वा अहं वक्तुं शक्यते भवन्तः ज्ञातुमपि शक्यते अतः गीतामपि भवतः भगवतः मुखात् अर्जुनस्य कर्णं प्रति न कृतवान् इति अहं चिन्तयामि भगवान् कृष्णः तस्य अन्तरङ्गतः अर्जुनस्य अन्तरङ्गं प्रति गीतां गीतासन्देशं दत्तवान् कर्णमुखात् कर्णद्वारा तादृशं रीति नास्ति भगवतः अन्तरङ्गतः अर्जुनस्य अन्तरङ्गं प्रति सः पूर्णं गीतोपदेशं दत्तवान् अर्जुनस्य किम् अभवत् युद्धभूम्यां प्रथमदिने एव अर्जुनस्य विषादम् अभवत् निराशा अभवत् प्रथम अध्यायस्य नाम एव प्रथम अध्यायस्य नाम कोऽपि वक्तुं शक्यते अत्र अर्जुनविषादयोगः प्रथम अध्यायस्य नाम एव अर्जुनविषादयोगः विषादः अपि योगः भवति भवति वा विषादः अपि योगः भवति वा इति एकः प्रश्नः ज्ञानयोगः भक्तियोगः कर्मयोगः तादृशं बहवः योगाः वयं योगान् वयं श्रुतवन्तः एव परन्तु विषादः कथं योगः भवति इति प्रश्नः अर्जुनस्य निराशा भवति सः रोदनं करोति सः बहवः कार्याणि तत्र उक्तवान् एव अहं पलायनं करोमि अहं सन्यासं स्वीकरोमि मम एतत् किमपि न आवश्यकं तादृशं परन्तु तस्य विषादः भगवान् योगरूपेण परिवर्तनं कृतवान् अतः एव अर्जुनविषादयोगः तस्य विषादं स्वीकृत्य इत्युक्ते अर्जुनस्य विषादं स्वीकृत्य भगवान् यदा तस्य औषधं दत्तवान् विषादः अपि योगः अभवत् एक अन्यदृष्ट्या वदामः चेत् युद्धक्षेत्रं भवान् किं भगवान् किं कृतवान् युद्धक्षेत्रं युद्धक्षेत्रे भगवान् एकं गुरुकुलं चालितवान् इदानीं पश्यतु गुरुकुलम् इत्युक्ते इदानीं तु गुरुकुलं बहु न्यूनमेव गुरुकुलम् इत्युक्ते पाठशाला युनिवर्सिटि कालेज् तादृशं तदेव गुरुकुलं परन्तु इदानीं गुरुकुले युद्धम् एव चलति स्कूल् मध्ये युद्धं कालेज् मध्ये युद्धं पेरेण्ट् टीचर् असोसियेशन् युद्धं तादृशं युद्धमेव चलति परन्तु भगवतः सान्निध्येन युद्धभूमिः अपि गुरुकुलं गुरुकुलं जायते तदेव भगवतः स्पेशालिटि यत्र भगवान् अस्ति ईश्वरीयसान्निध्यम् अस्ति तत्र किं भवति युद्धभूमौ अपि शान्तिः भवति समाधानं भवति तस्मात् भगवद्गीता किरण् महोदय किञ्चित् समयपूर्वमेव उक्तवान् अस्माकं मनसि अस्माकं गृहे अस्माकं जीवने
भगवद्गीता अस्ति चेत् अहम् अपि वयम् अपि शान्तिम् अनुभवामः। परन्तु मम जीवने भगवद्गीता कथम् आगच्छति? मम जीवने भगवद्गीता भवितव्यं चेत् भगवतः अनुग्रहम् आवश्यकमेव। मम अन्तरङ्गे दुर्योधनः एव उपविशति चेत् तस्य वाक्यमेव आगच्छति। परन्तु मम अन्तरङ्गे अर्जुनः अस्ति चेत् भगवतः वाक्यं मम अन्तः आगच्छति। भगवान् तु सर्वत्र सर्वदा वदति, किन्तु वयं श्रोतुं पात्रं भवितव्यं, श्रोतुम् अर्हता भवेत्। नास्ति चेत् वयं केवलं शृणुमः। एतानि सर्वाणि उत्तमानि कार्याणि लोके सन्ति, किन्तु केचन जनाः शृण्वन्ति, केचन जनाः न शृण्वन्ति। किमर्थं? भगवद्गीता तु सर्वदा अस्ति एव, परन्तु श्रोतुं मनः आवश्यकं, पठितुं मनः आवश्यकं। केवलं शृणोति चेत् न पर्याप्तं, श्रवणं प्रथमसोपानम्। प्रथमं दशदिनसम्भाषणशिबिरं, तत्र गत्वा वयं शृणोति, श्रुत्वा किञ्चित् निश्चयेन अवगच्छन्ति एव, अवगच्छामः एव। परन्तु द्वितीयसोपानमस्ति, द्वितीयसोपानं मननम्। मननम् इत्युक्ते मदीयं करणीयं, मम करणीयम्। केवलं श्रवणम् अनन्तरं मननं कर्तुं चेत् अपि पठनं न समाप्तम्। मननं करणीयं, प्रथमं श्रवणम् अनन्तरं मननं। यत् मया श्रुतं तत् मदीयं करणीयं, तदेव मननं। पुनः पुनः तस्मिन् विषये मननं करणीयम् इत्युक्ते चिन्तनं करणीयम्, पुनः पुनः श्रोतव्यम्। तृतीयसोपानमस्ति निधिध्यासः। निधिध्यासः इत्युक्ते प्राक्टिस् करणीयं। जीवने गीतां शृणुमः, गीताविषये चिन्तनं कुर्मः, किन्तु दुर्योधनः एव आचरामः चेत् कः लाभः? कोऽपि लाभः नास्ति। श्रवणं मननं निधिध्यासः चिन्तनं, तादृशम् अपि जीवनं वयं कुर्मः, वयं करणीयं। लघु लघु विषये अस्माकं जीवने अपि वयं लघु परिवर्तनं कर्तुं शक्नुमः एव। सर्वे वयं मनुष्याः एव, परन्तु मनुष्यस्य भेदः कः? एकस्मिन् स्थाने देवः अस्ति, एकस्मिन् स्थाने असुरः अस्ति। असुरः सर्वदा असमीचीनं कार्यं कुर्वन्ति, असुराः सर्वदा असमीचीनकार्यमेव कुर्वन्ति, देवाः सर्वदा समीचीनकार्यमेव कुर्वन्ति। तत्तु निश्चितमेव, वयं तु जानीमः एव। किन्तु मनुष्यस्य कार्यं कथम्? मनुष्यस्य कार्यं तस्य हस्ते एव अस्ति। सः असुराणां समीपम् अपि गन्तुं शक्यते, शक्नोति, देवानां समीपम् अपि गन्तुं शक्नोति। तदेव मनुष्यस्य वैशिष्ट्यं, तस्य हस्ते एव तत् वैभवम् अस्ति। असु इत्युक्ते इन्द्रियाणि, अस्माकं पञ्च ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि सर्वं वयं जानीमः एव। नेत्रं श्रोत्रं, नासिका, त्वक्, जिह्वा, पञ्च ज्ञानेन्द्रियाणि अस्ति। तेन द्वारा एव वयं विषयस्य सङ्ग्रहणं कुर्मः। किमपि अपि कथं वयं जानीमः? लोके किमपि अपि भवतु, वयं तु इन्द्रियद्वारा एव
वयं सर्वं जानीमः। लोके तु बहवः कार्याणि चलन्ति एव, बहवः विषयाः चलन्ति एव, परन्तु विषयेन सह यदा अहं संबंधं करोमि, मम संबंधः भवति, तदा एव मम प्रश्नः आगच्छति। उदाहरणरूपात् अहं वदामि चेत्, मम गृहम् इदानीं मूलगृहं केरलप्रदेशः अस्ति, तत्र बहवः कार्याणि इदानीं चलन्ति एव, मम कोऽपि सम्बन्धः नास्ति, परन्तु अहं दूरवाणीम् इदानीं करोति चेत्, मम तत्र मम भगिनी अस्ति, सा किमपि अपि कार्यम् उक्तवती चेत् मम कर्णद्वारा तस्मिन् विषयस्य उपरि मम सम्बन्धः जायते, सम्बन्धः जायते, अनन्तरं टेन्शन् आगच्छति, याक्षन् करणीयं, सर्वं सम्बन्ध रिलेशन् एव, सम्बन्धं स्थापनार्थं स्थापनानन्तरमेव अनन्तरं प्रश्न प्रोब्लम्स् आगच्छन्ति अस्माकं जीवने। विषयेन सह मम इन्द्रियाणि द्वारा अहं यदा सम्बन्धं स्थापयामि, मयि परिवर्तनम् आगच्छन्ति, प्रोब्लम्स् इत्युक्ते परिवर्तनानि आगच्छन्ति। एवमेव सम्पूर्णलोके बहवः विषयाः सन्ति, कुत्र अस्माभिः सम्बन्धः स्थापनीयः, कुत्र न स्थापनीयः, केन सह युद्धं करणीयं, केन सह न करणीयं, तादृशानि कार्याणि एव भगवान् गीतायां वदति। तदेव अस्माकं जीवनस्य परिवर्तनम् इति अहं वदामि। यदा वयं गीतां पठामः, अस्माकं जीवने किञ्चित् किञ्चित् परिवर्तनं भवेत्। सप्तशतं श्लोकाः अहं जानामि, प्रतिदिनं पारायणमपि करोमि, जीवने किञ्चिदपि परिवर्तनं नास्ति, कः लाभः? कोऽपि लाभः नास्ति। एतत् कार्यम् एकं टेप् रेकार्डर् अपि करोति, टेप् रेकार्डर् मध्ये ध्वनिमुद्रणं करोतु भगवद्गीता, तद् तत्रैव तिष्ठति, तादृशं न करणीयम्। अस्माकं जीवने परिवर्तनं करणीयं, तदेव भगवद्गीता सन्देशं। प्रतिदिनं भगवद्गीता पठनीयं, भगवद्गीता वयं पठामः चेत् लाभद्वयमस्ति अस्माकं कृते, एकं तु भाषापठनं, संस्कृतपठनमपि अस्माकं भविष्यति, अनन्तरं भगवद्गीतासन्देशमपि अस्माकं वयं पठितुं शक्नुमः। अतः प्रतिदिनम् अद्य आरभ्य प्रतिदिनं ये भगवद्गीता इतःपूर्वं न पठितवन्तः, प्रतिदिनम् एकं श्लोकं स्वीकृत्य प्रतिदिनं पठनं आरम्भं करणीयं। प्रतिदिनम् अस्माकं जीवने लघु लघु परिवर्तनं करणीयं। बहवः बालिकाबालकाः अत्र सन्ति, तेषां कृते अहम् अपि इति वदामि, प्रतिदिनं विद्यालय आन्लैन् क्लास् पूर्वं दशनिमिषं, पञ्चादशनिमिषं हस्ते यत् शक्यं तद् स्वीकृत्य प्रतिदिनं भगवद्गीतायाः एकमेकं श्लोकं स्वीकृत्य बैहार्ट् करणीयम्। अनन्तरं तद् अस्माकं जीवने अपि लघु परिवर्तनरीत्या उपयोगः करणीयः। तदेव अद्यदिन मम गीतासन्देशम्। अहं पञ्चादशनिमिषमेव उक्तवान् किरण् महोदय तस्मिन् समये, परन्तु किञ्चित् अधिकम् अहं स्वीकृतवान्, क्षम्यतां। मम भाषणं चिन्ता नास्ति महोदय, धन्यवादः। महोदयस्य बोधनं श्रवणम् अस्माकं कृते बहु लाभदायी भवति। महोदय बहु उत्तमरीत्या सर्वं विवरणं दत्तवान्। भगवद्गीतायाः प्रभावः अस्माकं जीवने वयं कथम् उपयोगं कर्तुं शक्नुमः, तस्य कथा उपयोगम् अपि कर्तुं शक्यते, तथा तेन के लाभाः भवन्ति, तथा कथं पठनीयं, प्रतिदिनं किञ्चित् पठित्वा अस्माकं जीवने तस्य उपयोगम् अपि नित्यं करणीयं, तेन एव अस्माकं जीवने ये केऽपि समस्याः भवन्ति तेषां सर्वेषां लाभं निवारणाय लाभं शक्यते। धन्यवाद महोदय। धन्यवाद महोदय, अस्माकं निवेदनं स्वीकृतवान् तथा अस्मान् बोधितवान्।
तदर्थम् अहं महोदयं धन्यवादः यच्छामि. महोदयः अन्यत्रापि अनन्तरं गन्तव्यमस्ति चेत् अनन्तरं कदापि निर्गन्तुं शक्यति. बहु बहु धन्यवादः महोदय. धन्यवादः.